महासङ्घं भीमकर्मावृगदरो मम स्वाहा। अनन्तविजयं राजा कुन्तिपुत्र युधिष्ठिरनकुलसहदेवश्च षोडशामणिपुष्पको ॐ स्वाहा। काश्यस्य परमेश्वराशि च महारथ दृष्टधर्म विराटस्य शस्त्रपुरुषपराजितो ॐ स्वाहा। द्रुपद द्रौपद सर्वशस्त्रपते सौभद्रश्च महाबाहु संक्रान्त प्रतापवान् पृथक् पृथक् ॐ स्वाहा। सौगुषो धातृराष्ट्राणां हृदयानि पदारयत् नमश्च पृथिवीं चैव तमदभ्यनादयन् ॐ स्वाहा। अथ व्यवस्थितान् दृष्ट्वा धातृराष्ट्रान् कवितयो भवति शस्त्रसम्पादे धनुर्धं पाण्डवं स्वाहा। ऋषिकेशमदलवाक्यमिदमाहो महीपते ॐ स्वाहा। अर्जुनवाच सेनयोरुभयोर्मध्ये रथं स्थापयं यच्छतो यावदिदा निरीक्ष्याहं युद्धकाममवस्थिता ॐ स्वाहा। मया सह युद्धव्यमस्मि जनसमुद्यमे ॐ स्वाहा। युष्मणानाम् अवेक्ष्येऽहं यो यतो अत्र समागत धातृराष्ट्रस्य दुर्बुद्धयुद्धेभ्यः चिकीर्षव ॐ स्वाहा। सञ्जय उवाच एवमन्तार्षिकेषु गुडाकेशेन भारतो सेनयोर्मध्ये स्थापयित्वा रथोत्तमम् ॐ स्वाहा। भीष्मद्रोणप्रमुखः सर्वेषां च महिषिताम् उवाच पार्थ समवेतान् गुणिति ॐ स्वाहा। तत्र पुष्यस्थितान् पार्थ पितॄन् पितामहान् आचार्यान् मातरान् मातॄन् पुत्रान् पौत्रान् सखीं सदा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि ॐ स्वाहा। तान् समीक्ष्य स कौन्तेय सर्वान् वन्दनवस्थितान् कृपया परयाविष्टो विषीदन्तमिदमब्रवीत् ॐ स्वाहा। अर्जुन उवाच दृष्ट्वा स्वजनं कृष्णो युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशोष्यति ॐ स्वाहा। वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संक्षते हस्तात् तव चैव परिदह्यते ॐ स्वाहा। न च शक्नोमि उपस्थातुं भवति पितृलकराजस हेतु किं न महि कृतनिमतराष्ट्रान्नो का प्रदेशा जनार्दन ॐ स्वाहा। पापमेवाश्रयमस्मान् तस्मान् वयमन्तं धातराष्ट्रं कर्तुं देव सुधा वयं यद् हन्तं सजनमन्यत ॐ स्वाहा। यदि माम प्रतिकारं शस्त्रं शस्त्रपाणिधातृराष्ट्रहन्तं तन्मे क्षमधनं भवेत् ॐ स्वाहा। सञ्जय उवाच एवमर्जनसङ्के रथयुतस्थोपाविशद्देशस्य शासनं चापं शोकसंविघ्नमानसो स्वाहा। तुष्टि समदानं यशोदशः भवन्ति भावबोधनामन्त एवो पृथगभाविदा ॐ स्वाहा। महर्षयो सप्त पूर्वे च तदा मनवस्सदा मद्भावा मानसा यातदेशामजुर्वैर्वा प्रजवै स्वाहा। एतावेव तु योगं च मम यो वेत्ति तत्ततः सोऽविकल्पेन योगेन युज्यते न तु संशय ॐ स्वाहा। अहं सर्वस्य प्रभवमत्त सर्वं प्रवर्तते इति मत्वा भजन्ते योधावावसमयत ॐ स्वाहा। मचित्तामदमित्रणा बोधयन्त परस्परं बोधयन्तश्च मां नित्यं तुष्यन्ते च रमन्ति च ॐ स्वाहा। तेषां सततयुक्तानां भजतां पृथक् ददामि युगं तं येन मामुपयन्ति ॐ स्वाहा। तेषाहमनुकम्पार्थमहमज्ञाननिमित्तं नाशयम्यात्मभावस्थिकरणं ॐ स्वाहा। अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं देवमाहिदेव भजं ॐ स्वाहा। निशिगुणक्षवाणिज्यमश्वकर्मस्वभावजं पुरीचर्यात्मकमधरमं ॐ स्वाहा। श्री कर्मणि अविरत समिसिद्धि भगवते नरो सकर्मो निरत यथा विन्दति वसेनो ॐ स्वाहा। यतो भक्तिर्भूतानां येन सर्वमिदं सकर्मणात्मकं। ॐ स्वाहा। सहजमजनमवन्ते सदोषमपीडते यत् सर्वाणं महिरुचेनो भुजनालिनी ईवयमिलित। ॐ स्वाहा। ओसकत बुद्धि सर्वत्र जितात्मा विगतस्पृहो नैष्कर्मो सिद्धिं परमां सन्नाशनयति गच्छति। ॐ स्वाहा। सिद्धिं प्राप्त यथा ब्रह्मो तदा भणति निबुधमे समासनैव कन्तयो निष्कायणसोयापरा। ॐ स्वाहा। बुद्धावेशोदया गतो ददात्मनमनियम्यचो सर्वदा दिनविषयां स्थिगतरागोदेशो मदविश्वस। ॐ स्वाहा। जीवितसेवेरवाशितयाको कायमानसो ध्यानयोगपरुनित्यवैरागं समोपाशितो। ॐ स्वाहा। ओमकारं मलमदर्पमकाममकृतं परिग्रहं विपञ्चोनिमसन्तु नः भुवाय कल्पते। ॐ स्वाहा। ब्रह्मभूतप्रसन्नात्मनसुतेन कांक्षति समसर्वेषु लभते परामो। स्वाहा। भगत माम विजनाति जावान्यस्तस्मि तत्ततो ततमाम तत्तव्यथा विशदे तदन्तराम। ॐ स्वाहा। सर्वकर्माणि यदि सदा करवान् मदपाश्रयो मदप्रसादादपनति शाश्वतो कालमयमं। स्वाहा। चेतसा सर्वकर्माणि मयि समनस्य मदपरं बुद्धियुगमुपासितमच्युतसततमव। ॐ स्वाहा। मच्चित्तो सर्वदुर्गाणि मदप्रसादादरिष्यति ततो चेतोऽहङ्कारात् नो स्पृश्यसि विनश्यसि। ॐ स्वाहा। यदहङ्कारमाश्रितमायोत्से इति मन्यसे मित्तायश व्यवसायते प्रकृतितां। ॐ स्वाहा। तावेन निर्भक्तशील सर्वणा वर्तं नित्यसि यन्मोहात् करिष्यसि अवशयपिता। ॐ स्वाहा। ईश्वर सर्वभूतानां नित्यशरणं भ्रामयन् सर्वभक्तानि यन्त्रूढानि मायया। ॐ स्वाहा। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् प्राप्तान्ति मत्सन्तां प्राप्स्यसि शाश्वतं। स्वाहा। इति ते ज्ञानमज्ञातं गुह्याद्वयधर्मया। ॐ स्वाहा। यो इदं परमगुह्या मद्भक्तो मद्भक्तेषु विदास्यति भक्तिमयि परां दत्त्वा मामेव यष्यसि असंशयो। स्वाहा। नो च तस्मान् मनुष्येषु शशीर्मे प्रियकृत्तमं भविता नो च मे तस्मात् अन्यो प्रियतरभुवे। ॐ स्वाहा। ओद्ध्येषते च यो यमं धर्मं संवादमावयो ज्ञानमजज्ञेन ते यः दुष्टोऽस्यामिति मे मतिः। ॐ स्वाहा। श्रद्धावाननसूय च शृणुयातव्यो नरो सोऽयति मुक्तो सोवान् लोकान् प्राप्नुयात् पुण्यकर्मणा। ॐ स्वाहा। तच्छीते तत्स्वतं पार्थो तया एकाग्रेण चेतसा तच्छिदज्ञानसम्मोहो प्रणश्यते धनञ्जय। ॐ स्वाहा। अर्जुन उवाच श्रोषां वदभूतमर्षणाम्। ॐ स्वाहा। व्यासप्रसादाश्रुतवानेतद्गुह्यं अहं गोधर्मं धर्ममिति यो या मन्यते तमसावृता सर्वार्थान् विपुलितांश्च बुद्धिः सा पार्थ तामसी। ॐ स्वाहा। धृत्पाय हर्यते मनप्राणेन्द्रियक्रिया योगिनामीचरेणाधीति सा पार्थ सात्विकी। ॐ स्वाहा। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलकर्मसिद्धिः सा पार्थ राजसी। ॐ स्वाहा। ययसपैनं भयं सुखं विषादं मदनेव च न विमुञ्चति दर्शनधृत् सा पार्थ तामसी। स्वर्गामिदानीं त्रिविधं शृणु भरतर्षभो। अभ्यासादरमते यद्रोगुं यान्तमचने गच्छति। ॐ स्वाहा। यत्तदग्रे समीव परिणाम्यमृतमुपमं तत्शोकं सत्त्वं पुनरतमतमो बुद्धिप्रसादजमो स्वाहा। विषय इन्द्रियसंयोगात् यत्तदग्रे अमृतमुपमं परिणामि विष्णु। ॐ पूर्णहमं यशसि विष्णुर्जुहोति, य अस्मै विष्णुर्जुहोति स वरमस्मै ददाति, विष्णुवरं विदेशसधानि लोके। नमो ब्रह्मणदेवाय गो ब्राह्मणेताय च जगदेकाय कृष्णाय गोविन्दाय नमो नमः। नमो ब्रह्मणदेवाय गो ब्राह्मणहिताय च जगदेकाय कृष्णाय गोविन्दाय नमो नमः। नमो ब्रह्मणदेवाय गो ब्राह्मणहिताय च जगदेकाय कृष्णाय गोविन्दाय नमो नमः। ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ स्वाहा। ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ स्वाहा। इदं कृष्णाय इदं।